गीतासु गीता कर्तव्यातिमन्यैः शास्त्रविस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिसृता। अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। अस्मद्गुरुपरम्परायै नमो नमः। श्रीमद्गीताभाष्ये 12 अध्यायः। तत्र मन्येऽहं 17 श्लोकः। न 16 श्लोकः। यः सः मे प्रियः इति श्रीकृष्णः क्षम्यतां 15 श्लोकः। यस्मान्नो द्विजते लोको लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः। पूर्वतनश्लोकद्वये अनभिसंहितकर्मफलनिष्ठस्य उपादेयाः गुणाः के भवेयुः इति तदुपपाद्य अद्वेष्टा सर्वभूतानाम् इत्यादिना इदानीं तदेव अनुवर्तयति। एतादृशः एव मद्भक्तः मत्कृते प्रियः, अतः एतादृशगुणकः जीवः भवेत्, एतादृश सद्गुणसम्पन्नः भवेत्, तदानीमेव सः मत्स्वीकारार्हः भवति, सः मे प्रियो भवति। एतादृशगुणविशिष्टो भवति चेत् तदानीं परमपुरुष आराधनरूप कर्मनिष्ठा स्थिरा भवति। मदाराधनरूपमेव कर्म अनुतिष्ठति। अतः मयि एव मनः भवति। मयि निरन्तरं मनः स्थिरं भवति चेत् मद्ध्यानपरो भूत्वा मदनुसन्धानपरो भूत्वा मदुपासननिरतो भविष्यति। अतः भक्तिमान् अयं मदापरोक्ष्यज्ञानं मद्दर्शनसमानाकारं ज्ञानं साक्षात्कारम् अवाप्नोति, मोक्षमधितिष्ठति। अतः मदवाप्तौ विद्यमानः अयं मार्गः। अतः त्वं मत्प्रियो भवितुं ये गुणाः अपेक्षिताः तान् गुणान् एतान् आर्जय, अर्जनं कुरुष्व, संग्रहं कुरुष्व, तदर्थं प्रयत्नरतो भव इति अतिसुलभं मार्गं परमपुरुषः श्रीकृष्णः अर्जुनं निमित्तं कृत्वा
उपदिशति। कर्मपरः मदाराधनरूपकर्मानुष्ठानपरः तस्य उपादेयः गुणः कः इति चेत् हर्षामर्षभयोद्वेगैः यः मुक्तः। लोकः अपि यस्मात् नोद्विजते, लोकात् अपि यः न उद्विजते। लोकात् प्रपञ्चात् अपि टेन्शन् नास्ति, स्वस्मादपि प्रपञ्चस्य कृते टेन्शन् नास्ति, उद्वेगो नास्ति। लोके गृहे बहिस्तात् अन्तः यत्र क्वापि हर्षो भवतु, मरुषः भवतु, भयः भवतु, उद्वेगो वा भवतु, तेभ्यः सर्वेभ्यः अपि अयं मुक्तः भवति। सर्वं समानम्। हर्षोऽपि समानः, मर्षोऽपि समानः, भयोऽपि समानः, उद्वेगोऽपि समानः। अतः सः एतैः सर्वैः अपि मुक्तः। तदुपपादयन्ति आचार्याः भाष्ये। यस्मात् कर्मनिष्ठात् पुरुषात् निमित्तभूतात् लोकः न उद्विजते। यः लोकोद्वेगकरं कर्म किंचिदपि न करोति इत्यर्थः। लोकाच्च निमित्तभूतात् यः न उद्विजते यमुद्दिश्य सर्वलोकः न उद्वेगकरं कर्म करोति सर्वविरोधित्वनिश्चयात्। अतएव कश्चन कंचन प्रति अमर्षेण कंचन प्रति भयेन कंचन प्रति उद्वेगेन मुक्तः। एवं भूतः यः सः अपि मे प्रियः। यः स्वकीय कर्मणि निष्ठः, स्वकीयं कर्म आश्रमोचितं वर्णोचितं दायित्वोचितं आराधनरूपं कर्म, लौकिकं वैदिकं सर्वमपि तादृश सर्वकर्मणि आराधनरूपे कर्मणि यः निष्ठः तस्मात् लोकः न उद्विजते। हम भी बोलते हैं वो निष्ठा से अपना काम कर रहा है, उससे हमें कोई टेंशन नहीं। जो निष्ठा से अपना काम अपने समय में व्यवस्थित रूप में कर रहे हैं, उनसे किसी को कभी भी कुछ भी टेंशन नहीं है। दूसरे का काम में हाथ लगाए, दूसरे का अपनाए, तभी ही टेंशन है, उद्वेग है। हम जब तक हमारा काम में है तब तक कदापि उद्वेगः नास्ति। अस्मत्कृते उद्वेगः किं? लोकः अस्मत्परस्तात् उद्विग्नो न भवति। तदेव स्पष्टयन्ति यः लोकोद्वेगकरं कर्म किंचिदपि, किमर्थमिति चेत् सः स्वकर्मणि निरतः, स्वाराधने निरतः। अतः लोकोद्वेगकरं कर्म किमपि न करोति। अतः लोकेन सह सार्वकालिकी मित्रता, कदापि द्वेष एव न भवति लोकेन सह।
जिसको दूसरे का काम में हाथ लगा रहा है, कुछ न कुछ अनपेक्षित कर रहा है, अपना छोड़ दिया है, उसको ही दूसरे से भीति और अपने से उनको भीति। उद्वेगः तत्रैव उपजायते। तदेव पुनः स्पष्टयन्ति अग्रे। लोकान्नोद्विजते च यः लोकाच्च निमित्तभूतात् यः न उद्विजते सः स्वकर्मणि निरतः। लोकः किं वा करोतु तद्विषये चिन्ता नास्ति। लोकादपि निमित्तभूतात् यः न उद्विजते, उनको ये करना था, करे तो अच्छा, इतना बोल सकते हैं, परंतु उसको पूरा परिमार्जन करना तो इनका कहाँ हाथ में है ही नहीं। केवल अपने काम करने में अपने के लिए अधिकार है। अन्येषां कृते मार्गदर्शनं केवलं कर्तुमर्हति, परंतु पूर्णरूपेण अहम् आपादतलं परिवर्तयामि इत्याकारकं तु कर्तुं न शक्नोति। तद्हस्ते नास्त्येव। एतदुचितम् एतदनुचितम् इत्येव किमपि कदाचित् अपेक्षितं चेत् विवेकेन मार्गदर्शनं कर्तुमर्हति इत्यर्थः। अतः लोकाच्च निमित्तभूतात् यः न उद्विजते, लोकनिमित्तादपि उद्वेगं न प्राप्नोति। नाम कोऽर्थः? यः स्वकर्मणि निरतः तत्कृते क्लेशं लोकः अपि न उत्पादयति। वो अपने घर में, अपने व्यवस्था में, अपने के लिए अपना कर्म को कर रहा है। हमारे में कभी भी हाथ नहीं लगाया, नहीं लंबाया। कदापि अस्मत्कृते तदीय कर्मणा क्लेशोऽपि नास्ति। अतः लोकः अपि न उद्विजते। लोकः अपि कदापि एतद् विरुद्धं कर्म किमपि न करोति। उनके लिए तकलीफ नहीं देना है, क्योंकि वो अपना कर्म अपने सीमा में, अपने सीमा में उचित रूप में किसी को तकलीफ ना हो ऐसा कर रहा है। अतः स्पष्टयन्ति आचार्याः यमुद्दिश्य सर्वलोकः न उद्वेगकरं कर्म करोति। एतादृशं कर्मनिष्ठं कर्माराधकं स्वकर्माराधकं लोकः अपि कदापि उद्वेगकरं कर्म न करोति। किमर्थमिति चेत् एषः सर्वविरोधी। कस्यापि विरोधी एव नास्ति चेत् उद्वेगकरं कर्म किमर्थं लोकः करोति? क्रूरप्राणिनः अपि एतस्य कृते अनुकूलाः भवन्ति। आगत्य एतत् कृते कदापि प्रतिबन्धं न करोति। एतदीयं स्वकीयं कर्म सात्विकं कर्म इत्यालोच्य क्रूराः अपि तूष्णीं दूरे एव तिष्ठन्ति। एतस्य सत्कर्म आलोक्य तदानन्दमनुभवन्ति। एषः विरोधी एव नास्ति चेत् किमर्थं सः एतत् कृते उद्वेगकरं कर्म कुर्यात्? सात्विकात्, परमसात्विकात्, ऋषिसदृशात् योगिनः परस्तात् क्रूरप्राणिनः कृते अपि कदापि क्लेशो नास्ति। अतः
अत्यन्तं क्रूरप्राणिविशेषः अपि योगिनां सतां सत्पुरुषाणां भगवदाराधननिष्ठानां कृते अनुकूलाः एव भवन्ति, न प्रतिकूलाः। तदेव वयं महापुरुषाणां बहूनां चरित्रादिषु आलोकयामः। साक्षात् नीलकण्ठवर्णिरूपेण यदा कानने आसीत् तदानीमपि ग्रामीणाः भीताः आसन्, परन्तु एषः सदुपासकः भगवदनुसन्धानशीलः साक्षात् स एव कदापि भीतः नाभूत्। प्रत्युत तेषां सर्वेषां कृते साधुता परिपाठः अभवत्। अतएव एवं रूपेण वर्तते इति कृत्वैव हर्षामर्षभयोद्वेगैर्मुक्तः कश्चन प्रतिहर्षेण कश्चन प्रति अमर्षेण कंचन प्रतिहर्षेण कंचन प्रति अमर्षेण कंचन प्रति भयेन कंचन प्रति उद्वेगेन कस्यचित् परस्तत्वा स्वापरस्ताद्वा तत्र हर्षेण एते युक्तः न भवति। हर्षोऽपि नास्ति, उद्वेगोऽपि नास्ति, भीतिरपि नास्ति, अमर्षः अपि नास्ति। अतः एवैः सर्वैः अपि अयं मुक्तः। तत्तादृशः एव कर्मनिष्ठः फलसम्बन्धरहितकर्तृत्वत्यागपूर्वककर्मनिष्ठः भगवदाराधनरूप प्रेमपूर्वककर्मनिष्ठः। कर्म अपि आराधनरूपं भगवत्कैङ्कर्यरूपं भगवत्सेवारूपं। सेवायां प्रेमाभिष्वङ्गविशेषः अपि भवेत्। तदानीमेव तत् भगवत्कृते अत्यर्थप्रियं भवति। अतः अत्यर्थप्रियकर्मनिष्ठः यः सः मे प्रियः, यः स च मे प्रियः। तादृशः अपि भक्तः कर्मनिष्ठः मत्कृते प्रियः इति श्रीकृष्णः उपदिशति। यस्मान्नोद्विजते लोको लोकान्नोद्विजते च यः हर्षामर्षभयो भयोद्वेगैः मुक्तो यः स च मे प्रियः। अग्रे षोडशः श्लोकः। अनपेक्षशुचिर्दक्षः उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः। पुनरपि तस्मिन् नाम कर्मनिष्ठे अनभिसंहित कर्मफल निष्ठस्य उपादेय गुणानेव उपपादयति। सः शुचिः
न कस्माच्चिदपि किमपि अपेक्षते सर्वस्मादपि लौकिकात् पूर्णरूपेण उदासीनः भगवद आराधनरूपं कर्म करोति अतः व्यथा अपि नास्ति व्यथारहितः सर्वारंभ परित्यागी शास्त्रीय व्यतिरिक्तं किमपि कर्म आयाति चेत् तत्कर्तुं न अग्रे सरति शास्त्रीयं भगवदाराधनरूपं दायित्वोचितं कर्मोचितं वर्णोचितं आश्रमोचितं पारंपरिकं योग्यमेव कर्म कर्तुम् आरभते तत्सर्वं तद्भिन्नं कदापि न तत्तादृशः एव मे प्रियः तत्तादृशः एव अनभिसंहितकर्मफलनिष्ठः लौकिकं वैदिकं वा निखिलमपि भगवद आराधनरूपमेव कर्तुमर्हति लौकिकमपि कदाचित् स्वशरीर संरक्षणाद्यर्थम् अपेक्षितं चेदपि यावदपेक्षितं तावदेव अवलम्ब्य करोति तस्मादधिकं न किं कुर्यामहम् एतस्मादपि अधिकं सम्पाद्य अर्थादिकम् इत्येव चिन्तयति एतादृशं विचिन्तनं बहूनां सत्पुरुषाणां सविधे वयं प्रायः आलोकयामः अपि कदुतरः तदेव उपवर्णयति तत्र भाष्यम् अनपेक्षः आत्मव्यतिरिक्ते कृत्स्ने वस्तुनि अनपेक्षः शुचिः शास्त्रविहितद्रव्यवर्धिकवर्धितकायः दक्षः शास्त्रीयक्रियोपादानसमर्थः अन्यत्र उदासीनः गतव्यथः शास्त्रीयक्रिया निर्वृत्तौ अवर्जनीयशीतोष्ण परुषस्पर्शादिदुःखेषु व्यथारहितः सर्वारम्भपरित्यागी शास्त्रीयव्यतिरिक्तसर्वकर्मारम्भत्यागी यः एवं भूतो मद्भक्तः स मे प्रियः आचार्याः अस्य श्लोकस्य अर्थ अवबोधने परमपुरुषस्य श्रीकृष्णस्य परात्परस्य भगवतः अंतर्निहितं तत्त्वम् अर्थम् अवगत्य यदपेक्षितं तदेकमेव पदं संयोज्य तदाधारेण तदीयं श्लोकार्थं परमपुरुषेण उपदिश्यमानम् अर्थतत्त्वम् अस्मत्कृते व्याख्यानद्वारा अवबोधयन्ति अनपेक्षः किमपि न अपेक्षते परन्तु करोति खलु इति चेत् तत् परमपुरुषेण विहितम् अतः करोति यद्विहितं तत् शास्त्रीयम् आश्रमोचितं वर्णोचितं दायित्वोचितम् अतः तत्सर्वं करोति तद्भिन्नं न करोति अशास्त्रीयं न करोति अशास्त्रीयं यद्वर्तते तत्सर्वम् आत्मव्यतिरिक्तं शास्त्रीयम् इति चेत् आत्मसन्निहितम् अध्यात्मसन्निहितं भगवत्सन्निहितमेव कर्म करोति भगवदाराधनरूपमेव कर्म करोति
तदत्यर्थ प्रियमेव आराधन रूपं कर्म तत्कृते करोति, उचितमेव कर्म करोति, अन्यत्र अपेक्षा नास्ति। अशास्त्रीये आत्मव्यतिरिक्ते अपेक्षामेव न स्थापयति। आत्मसन्निहितं किमपि अस्ति चेत् तत्सङ्ग्रहं करोति, तदपेक्ष्य अङ्गीकरोति, तदपि तद् आराधनार्थम्। आत्मव्यतिरिक्ते वस्तुनि न अपेक्षां धरते, अतः अनपेक्षः शुचिः शुद्धः। शुद्धिः कथम् इति चेत् अध्यात्मयोग्यत्वेन रूपेण शुद्धिः। स्वशरीरं, स्वेन्द्रियं, स्वबुद्धिं, स्वमनः सर्वमपि अध्यात्मयोग्यत्वेन रूपेण शुद्धं परिरक्षति। अतः शास्त्रविहितद्रव्यैः एव स्वकीयं शरीरम् इन्द्रियादिकं निखिलमपि वर्धयितुम् अभिलषति। अशास्त्रीयं द्रव्यं किमपि आयाति चेत् तदुपभुज्य तदुपयुज्य तद्वारा शरीरस्य वृद्धिर्न कामयते। अत एव सात्विकानामेव सत्त्वगुणभूयिष्ठानामेव भगवता अनुगृहीतानामेव शास्त्रे विहितानामेव द्रव्याणां पदार्थानां शाखादीनां धान्यादीनां सर्वेषाम् उपयोगः सदुपयोगः ततोप्यधिकं कदापि न। अशास्त्रीयद्रव्यम् उपयुज्य स्वशरीरं न वर्धयति। शास्त्रीयमेव शास्त्रविहितद्रव्यवर्धितकायः स एव शुचिः दक्षः। शास्त्रीयक्रियायां दक्षः योग्यः। तत्सर्वं कर्म नित्यनैमित्तिकप्रायश्चित्तादिकं यत्किमपि कर्म भगवदाराधनरूपं वर्तते, भगवता अनुगृहीतं वर्तते, स्वदायित्वानुगुणम् अनुगृहीतं वर्तते, तत्सर्वम् अनुष्ठाने अपि दक्षः समर्थः। क्रियायां क्रियोपादानसमर्थः, शास्त्रीयक्रियोपादानसमर्थः। अशास्त्रीयां क्रियां कदापि न स्वीकरोत्यपि। इदं वा इदम् अध्यात्मसङ्गतं नास्ति, मत्कृते योग्यं न भवति, अहं न करोमि इत्येव कदाचित् दूरे तिष्ठति, सुदूरं गच्छति। तादृशस्थलमेव तत्कृते योग्यरूपेण न भाति। यत्र शास्त्रीयं कर्म क्रियादिकं भवति तत्रैव तन्मनः लगति, आकर्षितं भवति इत्यर्थः। तदन्यत्र अशास्त्रीयेषु उदासीनः। उदासीनः इति चेत् तत्कृते किमपि स्वीयाम् इच्छां वा कदाचिदपि न प्रकाशयति। उदासीनवदासीनः तूष्णीं तिष्ठति इत्यर्थः। गतव्यथः गतव्यथः व्यथारहितः। क्रियायाः अनुष्ठाने व्यथां नानुभुङ्क्ते।
शास्त्रीय द्रव्य उपयोगेन कष्टं नानुभुङ्क्ते। शास्त्रीय द्रव्योपयोगेनैव स्वशरीरं वर्धयितुं कायं वर्धयितुम् अभिलषति। तद्भिन्नं समायाति चेदपि न स्वीकरोति, तेन व्यथा न भवति तत्कृते। शास्त्रीय क्रियाजात अनुष्ठान विषये भगवद आराधनादि अनुष्ठान समये यद्यद्वन्द्वमायाति तत्सर्वं सहते। शीतोष्ण सुख दुःखेषु समः। भगवद आराधन रूप क्रियायां भगवता अनुगृहीत क्रियायां आराधन रूप क्रियायां शीतोष्णादि द्वन्द्वं सहते। अद्य अधिकं शैत्यं वर्तते इति कृत्वा प्रातरुत्थाय सन्ध्यां न करोति, 12वादनानन्तरं करोति इति न। कियद्वा शैत्यं भवतु तत् समये निर्वर्तनीयं। समये निर्वर्तयितुमेव भगवतः आदेशः। तदपि भगवद आराधनरूपं खलु। भगवत् प्रेम अभिष्वङ्गेनैव खलु एषः अनुतिष्ठति। अतः तत्कृते यत्र प्रेमास्पदत्वं, यत्र प्रीतियुक्तत्वं, तत्र द्वन्द्वादिकं किमपि अस्मान् न प्रतिबन्धयन्ति। अतः शीतोष्ण सुख दुःखादिकं सर्वमपि सहते। परन्तु शास्त्रीय क्रिया या वर्तते सा अनुष्ठेया एव, कार्या एव, प्रवर्तनीया एव इति तत्र निश्चित मनाः सः। शास्त्रीय व्यतिरिक्त शास्त्रीय क्रिया निर्वृत्तौ अवर्जनीय शीतोष्ण परुषस्पर्शादिकमपि स्पर्शस्पर्शादि दुःखेनापि दुःखेष्वपि व्यथारहितः गतव्यथः। गतः गता व्यथा यस्मात् सः गतव्यथः। व्यथा नाम दुःखं। गतदुःखः दुःखं किंचिदपि न भवति। यद्यपि द्वन्द्वेपि औष्ण्यम् आनन्ददायकं भवति, शैत्यं क्लेशदायकं भवति, तत् सहते। परन्तु समये काले आराधनरूपं कर्म यद्वर्तते तत् अनुतिष्ठत्येव। नित्यनैमित्तिकप्रायश्चित्तादिकं दायित्वोचितं सर्वमपि कर्म। बहवः सत्पुरुषाः लोके सर्वं स्वकीयं कार्यं समये कर्तुम् उद्युक्ताः भवन्ति। ते मत्प्रियाः इति वदति भगवान् श्रीकृष्णः। ये सर्वं कार्यम् आराधनरूपं नित्यनैमित्तिकप्रायश्चित्तादिकं लौकिकं वैदिकं निखिलमपि कर्म प्रेमरूपेण समये अनुतिष्ठन्ति, व्यथारहिताः अनुतिष्ठन्ति, दुःखम् इति सम्भाव्य न। किम् एतस्मिन् मासे धनुर्मासे एतत् समये उत्थाय शीघ्रं गत्वा तत्समये शैत्यं सोढ्वा कर्तव्यं खलु इत्याकारिकां भावनामपि न धारयन्ति। ते मत्प्रियाः। एष एव तस्य कर्मनिष्ठस्य भगवदाराधनरूपकर्मनिष्ठस्य अनभिसंहितफलकर्मनिष्ठस्य गुणः।
एवं भूतः मद्भक्तः मध्यानपरः मदनुसन्धानपरः मत्कृते प्रियः इति भक्ति। अनपेक्षशुचिर्दक्षो दक्ष उदासीनो गतव्यथः सर्वारंभ परित्यागी। तदत्यन्तम् अद्भुतम्। शास्त्र व्यतिरिक्तं किमपि कर्म आयाति चेत् तस्य आरम्भमेव न करोति। सः भक्तः भगवदधिष्ठितः अध्यात्मसम्पन्नः, अतः अध्यात्म व्यतिरिक्तं कर्म भवति चेत् अशास्त्रीयं भवति, तदारम्भमेव परित्यजति। ओह एतद्वा भगवत्सम्बन्धो नास्ति इति कृत्वा दूरे तिष्ठति। यस्य यत्र अधिकाधिकं भगवत्सम्बन्धः, यत्र अधिकाधिकम् आत्मसम्बन्धः परमात्मसम्बन्धः, तत्तादृशे कर्मणि एव एते रताः भवन्ति। तद्व्यतिरिक्तेभ्यः सर्वथा दूरे गच्छन्ति। कियत् दूरे गच्छन्ति चेत् तस्य आरम्भमेव न कुर्वन्ति। प्रायः सत्पुरुषाः अध्यात्मनिष्ठाः भक्ताः भगवन्मन्दिरनिर्माण, तदाराधना, तद्व्यवस्था, तज्जीर्णोद्धारादिकं तत्तादृशादिषु एव कर्मसु निरताः भवन्ति, न तु तदन्येषु। कदाचित् जनतायाः कार्यादिकं कर्तव्यं चेदपि तत्रापि अध्यात्मसम्बन्धो अस्ति चेदेव कर्तुं पारयन्ति, अथवा अध्यात्मसम्बन्धं समायोज्यैव कर्तुम् इच्छन्ति। सत्पुरुषाः भगवदभिमुखाः तदाराधनरताः वैद्यशालादिकं निर्मातव्यं चेदपि रोगिणां कृते अपि अध्यात्मसम्बन्धादिकं योजयितुं योग्यरूपेण वर्तते चेदेव तत्कर्म आरभन्ते। धनकनकादि अर्जनार्थं न हि कदापि, तत्तु लौकिकं भवति। तदपि अध्यात्मसम्बद्धं चेत्, योगयुक्तं चेत्, आर्ष आर्य वैद्यादि समायुक्तं चेदेव परमपुरुषेण सह जीवानां समायोजनार्थं लोकस्य सम्बन्ध अवाप्त्यर्थं कदाचित् तत्तादृशेषु कर्मसु तत्तादृशकर्मणि निरताः भवन्ति। तद्भिन्नेभ्यः सर्वथा विरताः एव भवन्ति। अतः अशास्त्रीय सर्वकर्म परित्यागी। अशास्त्रीयं भवति चेत् किञ्चिदिव अशास्त्रीयत्वम् अवबुद्धं चेदपि तत्परित्यज्य दूरे भवन्ति। शास्त्रीय व्यतिरिक्त सर्वकर्म आरंभ परित्यागी तत्सादृशः एव मद्भक्तः योगयुक्तः मे प्रियः। अनपेक्षशुचिर्दक्ष उदासीनो गतव्यथः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः। यो न हृष्यति न द्वेष्टि। 17 श्लोकः।
न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः। परमपुरुषस्य कृते भक्तिमानेव प्रियः, अतः भक्तो भव। भक्तिः एव फलसङ्गकर्तृत्वत्यागरहितकर्मानुष्ठाननिरतस्य स्वभावः भवेत्, गुणः भवेत्, असाधारणगुणः भवेत्। अतः कर्मानुष्ठातुः गुणाः इमे एतादृशगुणाः भवन्ति चेत् सः अध्यात्मयोग्यो भवति, परमपुरुषप्रियो भवति। तदेव उच्यते यः न द्विषति न हृष्यति न द्वेष्टि शोकं न धारयति न कुत्रापि काङ्क्षाम् आकाङ्क्षां धरते शुभस्यापि परित्यागी अशुभस्यापि परित्यागी यो न हृष्यति यद्मनुष्याणां हर्षनिमित्तं प्रियजातं तत्प्राप्य यः कर्मयोगी न हृष्यति यच्च अप्रियं तत्प्राप्य यो न द्वेष्टि यच्च मनुष्याणां शोकनिमित्तं भार्या पुत्रा वित्तक्षयादिकं तत्प्राप्य न शोचति तथाविधम् अप्राप्तं च न काङ्क्षति यन्मनुष्याणां हर्षनिमित्तभार्या वित्तादि तदप्राप्तं च न काङ्क्षति इत्यर्थः। शुभाशुभपरित्यागी पापवते पुण्यस्यापि बन्धहेतुत्वविशेषात् उभयपरित्यागी एवं भूतो भक्तिमान् यः सः मे प्रियः। यो न हृष्यति हर्षं न धरते। मनुष्याणां कृते किमपि धनकनकादिकम् अवाप्तं चेत् हर्षो भवति, गिफ्ट रूपेण किमपि लब्धं चेत् आनन्दिताः, कदाचित् आनन्दतुन्दिलाः अपि भवन्ति। तत्तादृशं किमपि हर्षनिमित्तमेव एतत् कृते नास्ति। मनुष्याणां कृते यत् हर्षनिमित्तं किमपि प्रियजातं वर्तते तत्तादृशं एषः कर्मयोगी भगवदाराधनरूपकर्मनिष्ठः फलसङ्गकर्तृत्वत्यागरहितकर्मनिष्ठः यः कर्मयोगी सः तादृशं किमपि अवाप्य न हृष्यति, अधिकं हर्षम् आनन्दं न अनुभवते, यतोहि तस् प्रियेण सह अस्य बन्धो भवति अतः बन्धो न भवेत्, प्रियजातं प्राप्य न हृष्यति। यच्च अप्रियं प्राप्य न द्वेष्टि। लोके मनुष्याः किमपि अप्रियं प्राप्तं चेत् तदानीं दुःखिताः भवन्ति, केचन परमदुःखिताः भवन्ति, केचन तु स्वजीवनपूर्णं तद्दुःखे एव निपतिताः भवन्ति। तत्तादृशं कर्मयोगी यो वर्तते तत्कृते न भवितुमर्हति। संसारे एवं लग्नाः एवं रताः भार्या पुत्रादि धनक्षयादिना अपि दुःखिताः भवन्ति, अतिदुःखिताः भवन्ति। तद्दुःखं कदाचित् परिमार्ष्टुमपि न शक्यते, तथा भवन्ति। कर्मयोगी तु तत्तादृशं दुःखं न धरते। स उचितकर्मणि भगवदाराधनरूपकर्मणि निरतः, अध्यात्मरूपेणैव कर्मणि निरतः। अतः पत्नी पुत्रादि वियोगादिना क्षयादिना वा धनादीनां एते दुःखिताः अपि न भवन्ति।
अस्मदीयन्न अतः इदं धनं क्षीणं गतम्। ते तु अस्मदपेक्षया पूर्वमेव मुक्ताः पत्नीपुत्रादि विरहे जातेपि आनन्दमेव अनुभवन्ति, दुःखिताः न भवन्ति। अतिदुःखितास्तु सर्वथा। अतः वदति यच्च मनुष्याणां शोकनिमित्तं भार्यापुत्रादि भार्यापुत्रवित्तक्षयादिकं तत्प्राप्यापि वित्तक्षयो भवति चेत् भार्यापुत्रादि विरहः भवति चेदपि न शोचति। तथाविधं किमपि भार्यापुत्रादिकम् अवाप्तवान् अतः भार्यापुत्रादिकमेव मत्कृते सर्वदा भवेदित्येवं रूपेणापि न काङ्क्षति। मनुष्याणां कृते यत् हर्षनिमित्तम् आनन्दकारणभूतं भार्याप्राप्तिः, अनन्तरं पुत्रप्राप्तिः, पुत्रानन्तरं पुत्र्याः प्राप्तिः, सन्ततेः वृद्धिः, तदनुगुणरूपेण धनकनकादीनां प्राप्तिः, तेन आनन्दः भवति, हर्षो भवति लोकस्य कृते, मनुष्याणां कृते, सामान्यमनुष्याणां कृते। परन्तु ये परं भगवदाराधनरूपकर्मणि निरताः तत्तादृशानां कृते तेनापि अधिकः आनन्दः नास्ति। यतोहि तत् न काङ्क्षति सः। भार्यापुत्रादिकमेव मत्कृते भवेत् इत्यपि आकाङ्क्षां न धारयति। यत् प्रारब्धकर्माद्यनुगुणं वर्तते तदायाति चेदायाति। तद्वारापि मया आराधनादिकं कर्तव्यं चेत् मत्कृते प्राप्तं भवति, अन्यथा तु न। अतः ते आकाङ्क्षामपि न धारयन्ति। किमर्थम् इति चेत् पुण्यमपि धनकनकादिरूपेण अवाप्यमानं किमपि वर्तते चेत् फलादिकं तदपि एकं पापरूपमेव। यतोहि बन्धकारणम्। पत्नीपुत्रादिप्राप्तिः धनकनकादि अवाप्तिः अपि पुनः येनं बन्धे एव योजयति। यद्यपि मदीयपुण्यविशेषेण मत्कृते पत्नीपुत्रादिप्राप्तिः धनकनकादिप्राप्तिः इति स्यात्, परन्तु तदवाप्य पुनः संसारचक्रे एव बन्धितो भवति। अतः यथा दुःखम् अशुभं हेयं तथा शुभं सुखमपि हेयमेव। उभयोः मध्ये अन्यतरस्य सम्बन्धो अस्ति चेदपि एषः पुनः अत्रैव बद्धः भवति। अतः अशुभवत् शुभमपि परित्यजति, उभयपरित्यागी। पापवत् पुण्यस्यापि बन्धहेतुत्वात्, अशुभवत् शुभस्यापि बन्धहेतुत्वात्। भयपरित्यागी शुभाशुभपरित्यागी, पुण्यापुण्यपरित्यागी। सत्कर्म दुष्कर्मादिकं, दुष्कर्म तु परित्यक्तमेव, सत्कर्मादिकमपि परित्यजति, एतादृशम् इत्यर्थः। पुण्यकर्मादिकम् अधिकादधिकम् अन्यत् अनपेक्षितं कृत्वा तद्वारा बन्धितो भवितुमपि नेच्छति सः। एवं भूतः यः परमपुरुष आराधनरूपमेव कर्म फलसङ्गकर्तृत्वत्यागपूर्वकम् अनुतिष्ठति भक्तः, तत्तादृशः एव मे प्रियः, भक्तिमान् स मे प्रियः। यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति, शुभाशुभपरित्यागी भक्तिमान् यः स मे प्रियः। आहत्य 17 श्लोकाः अभवन्। अग्रे 18 श्लोकः, तद्वयं श्वः आलोकयामः।
जय श्री स्वामीनारायण।